ओम श्री गणेशाय नमः. यां ते चक्रू रामे पात्रे यां चक्रुमिश्रधान्ये आमे मानसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः कृकवा कावजे वायां कुरिरिनि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते कृत्यां कुपेव ददुः श्मशानेवा निचरक्नुः सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः पुरुषास्ते अग्नौ शङ्कसुखे च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम्. अपथयना जभारेणा तां पथेतः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या. यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः. कृत्यां कृतं वलगीनं मुलीनं शपथ्यय्यम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रू रामे पात्रे यां चक्रुमिश्रधान्ये आमे मानसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः कृकवा कावजे वायां कुरिरिनि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते कृत्यां कुपेव ददुः श्मशानेवा निचरक्नुः सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः पुरुषास्ते अग्नौ शङ्कसुखे च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम्. अपथयना जभारेणा तां पथेतः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या. यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः. कृत्यां कृतं वलगीनं मुलीनं शपथ्यय्यम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रू रामे पात्रे यां चक्रुमिश्रधान्ये आमे मानसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः कृकवा कावजे वायां कुरिरिनि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्. यां ते कृत्यां कुपेव ददुः श्मशानेवा निचरक्नुः सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्.
यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम् अपथयना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः कृकवा कावजे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते कृत्यां कूपे वदधुः श्मशाने वा निचरक्नुः सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम् अपथयना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः कृकवा कावजे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते कृत्यां कूपे वदधुः श्मशाने वा निचरक्नुः सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम् अपथयना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुः कृकवा कावजे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम् यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः
पुनः प्रतिहरामिताम्। यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः। शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते कृत्यां कूपेव ददुः श्मशानेवा निचरक्नुः। सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम्। अपथैना जभारेणा तां पथेतः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्या। यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्मभ्यं भगो भमग वदभ्यः। कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविर्थ्यस्त्वस्तया। अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः कृकवाकावजे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः। शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते कृत्यां कूपेव ददुः श्मशानेवा निचरक्नुः। सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः पुरुषास्ते अग्नौ संकसुखे च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम्। अपथैना जभारेणा तां पथेतः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्या। यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्मभ्यं भगो भमग वदभ्यः। कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविर्थ्यस्त्वस्तया। अवधूत चिंतन श्री गुरुदेव दत्त। ओम श्री गणेशाय नमः। यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मांसे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः कृकवाकावजे वायां कुरीरिणि अव्यां ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुर्गार्हपत्ये पूर्वाग्नावुत दुश्चितः। शालायां कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते कृत्यां कूपेव ददुः श्मशानेवा निचरक्नुः। सत्यनी कृत्यां यां चक्रुः पुनः प्रतिहरामिताम्। यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां ब्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम्। अपथैना जभारेणा तां पथेतः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्या। यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्मभ्यं भगो भमग वदभ्यः। कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविर्थ्यस्त्वस्तया।
अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. याम ते चक्रू रामे पातरे याम चक्रू मिश्र धान्ये आमे मानसे कृत्याम याम चक्रुः पुनः प्रति हरामिताम. याम ते चक्रुः कृ कवा कावजे वायाम कुरिरिणी अव्याम ते कृत्याम याम चक्रुः पुनः प्रति हरामिताम. याम ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्याम याम चक्रुः पुनः प्रति हरामिताम. याम ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते कृत्यां कूपेव ददुः श्मशाने वा निचरख्नुः सद्यनी कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः पुरुषास्ते अग्नौ संकसुके च यां म्रोकं निर्दाहं क्रौर्यादं पुनः प्रति हरामिताम्. अपथयना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्या. यशचकारण शशाक कर्तुं शश्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः. कृत्यां कृतं वलगीनं मुलीनं शपथ्येयं इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रू रामे पातरे यां चक्रू मिश्र धान्ये आमे मानसे कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः कृ कवा कावजे वायां कुरिरिणी अव्यां ते कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते कृत्यां कूपेव ददुः श्मशाने वा निचरख्नुः सद्यनी कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः पुरुषास्ते अग्नौ संकसुखे च यां म्रोकं निर्दाहं क्रौर्यादं पुनः प्रति हरामिताम्. अपथयना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्या. यशचकारण शशाक कर्तुं शश्रे पादमङ्गुरीं चकार भद्रमस्म भ्यम्भगो भमग वदभ्यः. कृत्यां कृतं वलगीनं मुलीनं शपथ्येयं इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया. अवधूत चिंतन श्री गुरुदेव दत्त. ओम श्री गणेशाय नमः. यां ते चक्रू रामे पातरे यां चक्रू मिश्र धान्ये आमे मानसे कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः कृ कवा कावजे वायां कुरिरिणी अव्यां ते कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुरेकशफे पशूनामा भयादति गर्दभे कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रूरमूलायां वलगं वा नराच्चां क्षेत्रे ते कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुर्गार्हपत्ते पूर्वाग्नावुत दुश्चितः शालायां कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सभायां यां चक्रुरधिदेवने अक्षेषु कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते चक्रुः सेनायां यां चक्रुरिश्वायुधे दुन्दुभौ कृत्यां यां चक्रुः पुनः प्रति हरामिताम्. यां ते कृत्यां कूपेव ददुः श्मशाने वा निचरख्नुः सद्यनी कृत्यां यां चक्रुः
पुनः प्रतिहरामिताम् यां ते चक्रुः पुरुषास्ते अग्नौ संकसुखे च यां म्रोकं निर्दाहं क्रौर्यादं पुनः प्रतिहरामिताम् अपथेना जभारेणा तां पथेताः प्रहिन्मसि अधीरो मर्याधिरेभ्यः समजभारा चित्त्या यशचकारण शशाक कर्तुं शस्त्रे पादमङ्गुरीं चकार भद्रमस्मभ्यं भगो भमग वदभ्यः कृत्यां कृतं वलगीनं मुलीनं शपथ्येयम् इंद्रस्तं हन्तु महता वधेनाग्निविध्यस्त्वस्तया. अवधूत चिंतन श्री गुरुदेव दत्त.